अस्य श्री अङ्गारकस्तोत्रस्य विरूपाङ्गिरस ऋषिः अग्निर्देवता गायत्री छन्दः भौमप्रीत्यर्थं जपे विनियोगः अंगारकः शक्तिधरो लोहितांगो धरासुतः कुमारो मंगलो भौमो महाकायो धनप्रदः ऋणहर्ता दृष्टिकर्ता रोगकृद्रोगनाशनः विद्युत्प्रभोरणकरः कामदो धनहृत् कुजः सामगानप्रियो रक्तवस्त्रो रक्तायते क्षणः लोहितो रक्तवर्णश्च सर्वकर्मावबोधकः सामगानप्रियो रक्तवस्त्रो रक्तायते क्षणः लोहितो रक्तवर्णश्च सर्वकर्मावबोधकः रक्तमाल्यधरो हेमकुण्डली ग्रहनायकः नामान्येतानि भौमस्य यः पठेत् सततं नरः ग्रहनायकः रक्तमाल्यधरो हेमकुण्डली ग्रहनायकः नामान्येतानि भौमस्य यः पठेत् सततं नरः ऋणं तस्य च दौर्भाग्यं दारिद्र्यं च विनश्यति धनं प्राप्नोति विपुलं स्त्रियं चैव मनोरमां वंशोद्योतकरं पुत्रं लभते नात्र संशयः योर्चयेद्दह्नि भौमस्य मङ्गलं बहुपुष्पकैः वंशोद्योतकरं पुत्रं लभते नात्र संशयः योर्चयेदह्नि भौमस्य मङ्गलं बहुपुष्पकैः सर्वनश्यति पीडा च तस्य ग्रहकृता ध्रुवं सर्वानश्यति पीडा च तस्य ग्रहकृता ध्रुवम् इति स्कन्दपुराणे अंगारकस्तोत्रं सम्पूर्णं सन्मङ्गलानि भवन्तु शुभमस्तु।